अनुपनीत धर्म निरूपणं समाप्तं वा? अथ अंकुरार्पणम्। अथ अंकुरार्पणं कार्यं चौल उपनयनादिषु गर्भाधानं पुंसवनं सीमंतो जातकर्म च नामकर्मान्नप्राशो च परित्यज्यैव कारयेत् इति वर्तते। अंकुरार्पणं कार्यम् इति इदानीम् उच्यते। परन्तु इदम् अंकुरार्पणम् इति यश्च संस्कारो वर्तते सत् संस्कारः चौलम् उपनयनम् इत्यादिषु कर्म प्रारंभात् पूर्वम् अंकुरार्पणं करणीयम्। उपनयन कार्ये अंकुरार्पणं भवति, चौलकार्येऽपि अंकुरार्पणं भवति। परन्तु गर्भाधानं पुंसवनं सीमन्तः जातकर्म नामकरणम् अन्नप्राशनम् इत्यादिषु संस्कारेषु अंकुरार्पणं न भवति। गर्भाधानं पुंसवनं सीमन्तो जातकर्म च नामकर्म अन्नप्राशो च परित्यज्यैव कारयेत्। तत्र अंकुरार्पणं न भवति। परन्तु चौलकार्ये उपनयनकार्ये च अंकुरार्पणं भवेदेव इत्युच्यते। अत्र गर्गो वदति गर्भाधानं पुंसवनं सीमन्तं नामकर्म च हित्वा अन्यत्र विधातव्यं मंगलापापनम् इति। अतः सीमन्ती अंकुरार्पणं न भवति। एतद्विहाय अन्य संस्कारेषु पुनः मंगलकरं यदंकुरार्पणं वर्तते तत् करणीयम्। अधिपातेषु कार्येषु प्रदोषकाले कुर्वीत पूर्वरात्रावथापि वा वास्तुकर्मणि चौले च स्याद्दिवैवाङ्कुरार्पणम् अधिपातेषु कार्येषु सद्य एवाङ्कुरार्पणम् इति वर्तते। प्रदोषकालः इति भवति अथवा पूर्वरात्रिः रात्रौ पुनः 12 घण्टातः पूर्वम् अंकुरार्पणं करणीयम्। पूर्वस्मिन् दिने अंकुरार्पणं कर्तुं शक्यते, परन्तु 12 घण्टातः पूर्वमेव अंकुरार्पणं करणीयम्। अपि च वास्तुकर्म इति वर्तते। वास्तुहोमः क्रियते। तत्र चौले च तदानीं पुनः अंकुरार्पणं पुनः स्यात् दिवा अंकुरार्पणं करणीयम्। दिवा एव अंकुरार्पणं करणीयं भवति। चौलकर्मणि अपि च वास्तुहोमकर्मणि च दिवा एव अंकुरार्पणं करणीयम्। यदा कालस्य अधिपातो भवति तदानीं शीघ्रमेव अंकुरार्पणं करणीयम्। कदाचित् किं भवति, अस्माभिः कदा अयं संस्कारः करणीयः इत्यालोचितो वर्तते, तदानीं विघ्नाः बहवः सम्भवन्ति सर्वत्र कार्येषु। अतः किं करणीयम्, यश्च कालः अत्र उल्लिखितः तं कालम् अनुसृत्य कर्तुं न शक्यते कदाचित्। एवञ्च कालातिपातः भवति। तदानीं यदा अवकाशः उपलभ्यते अस्माकं शीघ्रमेव तदानीम् अंकुरार्पणं करणीयम् इत्युच्यते। रात्रौ कर्तव्यत्वे हेतुमाः सैव बीजानामधिपः सोमः तस्माद्रात्रौ तु कारयेत् पालिकासु शरावेषु कर्तव्यं करकेषु वा अंकुरार्पणकर्मेतन् मांगल्यम् अथवा मंगल्यं वृद्धिकारणम् पात्रप्रभेदान् गर्गस्तु मुनिः सम्प्राह धर्मवित् सौवर्णं राजतं वापि ताम्रं मृण्मयमेव वा पात्रेषु मृत्स्नां निक्षिप्य ब्रह्मेन्द्रादिकदेवताः सम्पूज्य तत्र विधिवत् बीजावापन्तु कारयेत् इति वर्तते। अस्य अर्थः कः?
गर्गाचार्यः वदति रात्रौ अंकुरार्पणं करणीयम् इति उक्तं किल, तत्र कारणम् एवं वर्तते। यतः सर्वेषां बीजानाम् अधिपतिर्भवति चन्द्रः। एवञ्च यदा अंकुरस्य अपेक्षा अस्माकं बीजात् अंकुरम् उत्पद्यते, अतः चन्द्रस्य सम्पर्कः भवेदेव, तदावश्यकं भवति। अतः अंकुरार्पणं रात्रौ एव करणीयम् इति गर्गाचार्यः वदति। अपि च इदानीं कस्मिन् पात्रे बीजावापः भवेत्? पात्रे मृत्संग्रहणं करणीयम्। तत्र मृदि बीजानाम् अवापः भवेत्, तदेव अंकुरार्पणम् इत्युच्यते। एवञ्च कीदृशं पात्रम् आवश्यकम् इत्यस्मिन् विचारे उच्यते पालिका भवेत् इति उच्यते। पालिका इत्यस्य अर्थः कः? दीर्घीभूतं यत् मृत्पात्रं भवति तत् पालिका इत्युच्यते। श्रावः इत्युच्यते। श्रावः इत्यस्य यत् आच्छादनार्थं विस्तृतं यत् पात्रम् उपलभ्यते तत् श्रावः इत्युच्यते। एतेषु पात्रेषु मध्ये यत्किमपि पात्रं स्वीकृत्य तत्र अंकुरार्पणं करणीयम्। अंकुरार्पणम् इति यत् कार्यं वर्तते तत् मङ्गलकरं भवति, अस्माकम् अभिवृद्धिकारणं भवति। अतः धर्मज्ञः अयं गर्गमुनिः पात्रप्रभेदानपि आह। सः सुवर्णपात्रं, रजतपात्रम् अथवा ताम्रम् अथवा मृत्पात्रम् अंकुरार्पणाय उपयुज्येत इति वदति गर्गाचार्यः। अपि च एतेषु पात्रेषु कथम् अंकुरार्पणं करणीयम् इति चेत् बीजावापार्थं मृदावश्यकं भवति। अतः एतेषु पात्रेषु मृद् प्रपूर्य तत्र ब्रह्म इंद्रादि देवता देवान् आवाह्य शास्त्रोक्तप्रकारेण तत्र बीजस्य आवापः भवेत्। एतदेव अंकुरार्पणम् इत्युच्यते। एतावत् अत्र उक्तम्। तत्र शास्त्रोक्तक्रमेण बीजानाम् अवापः भवेत् इति उक्तम्। मन्त्राः के भवन्ति तत्र इत्यादिकम् अन्यत्र अस्माभिः द्रष्टव्यम्। अथ रक्षाबन्धः। रक्षाबन्धप्रकारोऽत्र विधिवत् प्रोच्यते अधुना इति उच्यते। रक्षाबन्धनप्रकारः शास्त्रोक्तक्रमारेण प्रकारेण इदानीं निरूप्यते। अस्मिन् विषयेऽपि गर्गाचार्यस्य वाक्यम् एवं वर्तते। सीमन्ते पुंसवने चैव चौल उपनयने तथा विवाहादिषु कार्येषु कांस्यपात्रेषु तण्डुलान् क्षिप्त्वा अथ पात्रे ताम्बूलं पुष्पाणि च फलानि च अग्निहोत्रस्य रक्षां च हरिद्रां च विशेषतः चषकाभ्यां समादाय कांस्यस्थे तण्डुले क्षिपेत्। दुकूलं मालिका सूत्रं कार्पासं च त्रिवृत् स्मृतं चतुरङ्गलमानेन पञ्चसप्ताङ्गुलेऽपि वा अथवा वृद्धवाक्यैस्तु यस्मिन् देशे यथोचितं तथैव कुर्यात् तत्सूत्रं 25 तन्तुभिः। विवाहे तन्तुभिश्चैव सीमन्ते 2 प्रकल्पयेत्। इतरत्र तु सर्वत्र सूत्रमेकं प्रकल्पयेत्। विश्वेत्तात इति मन्त्रेण बृहत्सामत्यनेन वा यथा सूत्रम् अधो मूलम् अग्रोर्ध्वं ग्रथयेत् तथा ग्रन्थेरुपरितां रक्षां ललाटे च विनिक्षिपेत्। विवाहादिषु सर्वत्र सङ्कल्पानन्तरं भवेत्। हस्तग्रहणकाले वा चतुर्थ्यां निशि मोचयेत्। पूर्ववत् करविन्यासं कङ्कतो अनेति मोचयेत् इति अत्र रक्षाबन्धन विधिः समाप्तः इत्युच्यते। एवञ्च रक्षाबन्धनं कुतः कदा करणीयं कस्मिन् काले
इत्येतत् सर्वं गर्गाचार्यः वदति। सीमन्ते पुंसवने तथा चौलकर्मणि उपनयनसंस्कारे विवाहसंस्कारे च कांस्य तत्र कांस्यपात्रम् उपलभ्यते। कांस्यपात्रे ताम्बूलं निक्षेपणीयं, पुष्पाणि, फलानि, एवं अग्निहोत्रस्य यत् रक्षा इत्युच्यते, भस्म इत्युच्यते। अग्निहोत्रकाले अस्माकं यदुपलब्धं भस्म वर्तते तत् विशेषरूपेण तत्र हरिद्राञ्च निक्षिपेत् एकस्मिन् कांस्यपात्रे। एतत् सर्वं निक्षेपणीयम् एकत्र। अनन्तरं चषकद्वयं स्वीकरणीयम्। चषकद्वये पुनः यत् रज्जुः वर्तते, चषकद्वयं तत्र उच्यते चषकाभ्यां समादाय कांस्यस्ते तण्डुले क्षिपेत् इति वर्तते। चषकद्वयं स्वीकरणीयं भवति। तत्र पुनः तत्र सूत्रं भवति। तत् सूत्रं पुनः कांस्यपात्रे तण्डुलं निक्षेपणीयं भवति। तत्रैव सूत्रमपि तत्रैव निक्षेपणीयं भवति। अनन्तरं दुकूलं भवति। इदानीं सिल्क् दुकूलम् इत्युच्यते। अस्माकं प्रदेशे रेश्मे इति उच्यते। सिल्क् भवति। तादृशं दुकूलं, कार्पासं दुकूलं न, किन्तु शुद्ध्यर्थं पुनः दुकूलम्, उत्तमदुकूलं स्वीकरणीयम्। अपि च मालिकासूत्रम् इति भवति किल, मालिकाकरणार्थं यत् सूत्रम् उपयुज्यते तत् मालिकासूत्रं भवति, तत् स्वीकरणीयम्। अनन्तरं कार्पासस्य वस्त्रत्रयं स्वीकरणीयं भवति। कार्पासञ्च त्रिवृत् स्मृतम् इति वर्तते। कार्पासस्य वस्त्रत्रयं स्वीकरणीयम्। एतत् सर्वमपि एकत्र स्थापयेत् इति उच्यते। अनन्तरं चतुरङ्गुलम् अथवा पञ्चाङ्गुलम् अथवा सप्ताङ्गुलं सूत्रं स्वीकृत्य, तत्सूत्रं किमर्थं, रक्षाबन्धनार्थं, तत् स्वीकृत्य तेन सूत्रेण बन्धनार्थं यथा आवश्यकं भवति तादृशं रक्षासूत्रम् अस्माभिः तदानीं रक्षासूत्रस्य निर्मितिः तदानीं भवेत् इति उच्यते। एतत् सर्वम् अत्र ग्रन्थे उक्तम्। अथवा इति उच्यते। अथवा गृहे ज्येष्ठाः भवन्ति, तद्वचनमादृत्य यस्मिन् देशे यथा उचितं भवति तथा सूत्रस्य निर्मितिः भवेत्। परन्तु विवाहकाले यत् सूत्रं हस्तयोर्मध्ये बध्यते तस्मिन् सूत्रे पुनः कति संख्या तत्र आवश्यकी इति चेत् तदुच्यते। तत्र विभिन्नानि सूक्ष्माणि सूत्राणि यानि वर्तन्ते तत् 25 सूत्रेभ्यः तत् रक्षाबन्धनस्य निर्मितिः भवेत् विवाहकाले। अनन्तरं सीमन्तकाले पुनः यत् रक्षाबन्धनं क्रियते तत्र पुनः सूत्रद्वयेन तत्र रक्षायाः निर्मितिः भवेत् इत्युच्यते। अन्यत्र अन्यसन्दर्भेषु पुनः अन्यप्रसङ्गेषु पुनः एकेनैव सूत्रेण
रक्षायाः निर्मितिर्भवेत् इत्युच्यते। अपि च अत्र उच्यते विश्वेत्तात्ता इति मन्त्रं वर्तते। तेन मन्त्रेण अथवा तत्तत् सूत्रानुसारं केचन आश्वलायन सूत्रानुयायिनः आपस्तम्भ सूत्रानुयायिनः इति भवन्ति। अतः तत्तत् सूत्रानुसारेण अर्थात् अस्माकं सम्प्रदायः इति वर्तते तत् सम्प्रदायमनुसृत्य तत्र अस्माभिः रक्षायाः बन्धनं करणीयम् इति उच्यते। तत्र पुनः तदुच्यते वृद्धवाक्यैस्तु यस्मिन् देशे यथोचितं तथैव कुर्यात् तत्सूत्रं पञ्चविंशति तन्तुभिः विवाहे तन्तुभिश्चैव सीमन्ते द्वे प्रकल्पयेत् इतरत्र तु सर्वत्र सूत्रम् एकं प्रकल्पयेत्। अपि तु विश्वेत्तेता इति मन्त्रेण बृहत् सामत्यनेन वा अर्थात् सतु मन्त्रः भवति। अन्यत्र बृहत् सामा इति मन्त्रविशेषः वर्तते। तेन सूत्रस्य रक्षायाः बन्धनं करणीयं भवति। यथा सूत्रम् अधोमूलम् अग्रोर्ध्वं ग्रथयेत् तथा इति बन्धनस्य प्रकारम् अत्र उच्यते। कथं बन्धनं करणीयम् इति चेत् सूत्रे पुनः तत्सूत्रं स्वीकृत्य तत्र अधोमूलं भवेत् अग्रभागः ऊर्ध्वं भवेत् तथा तत्र बन्धनं करणीयम् इत्युच्यते। रक्षासूत्रं तथा बन्धयेत् अनन्त बन्धनं कुर्यात्। एवं सूत्रं यद्वर्तते तस्य पुनः तत्र पुनः किञ्चित् बन्धनं कृतमस्ति सूत्रे एव। तत्र अग्निहोत्रस्य या रक्षा वर्तते तां रक्षां तत्र निक्षेपणीयम्। अर्थात् हुतं भस्म यद्वर्तते तस्य भस्मनः लेपः तत्र सूत्रस्य या ग्रन्थिर्वर्तते ग्रन्थेः उपरि तत्र अग्निहोत्रस्य हुतं भस्म यद्वर्तते तस्य स्पर्शः भवेत्। अपि च हुतं यद्भस्म वर्तते तत् भस्म पुनः ललाटस्य उपरि च धारयेत्। विवाहादि सर्वसंस्कारेष्वपि विवाहस्य संकल्प अनन्तरं रक्षाबन्धनं करणीयं भवति। अथवा पाणिग्रहणकाले रक्षाबन्धनं क्रियते। अथवा विवाहस्य चतुर्थे दिने रात्रौ पुनः विवाह अनन्तरं रक्षाबन्धनस्य पुनः विसर्जनं कदा इति चेत् विवाह अनन्तरं चतुर्थे रात्रौ रक्षाबन्धनस्य विसर्जनं भवेत् इति उच्यते। उपनयन संस्कारे पुनः एतत् सूत्रं पुनः चतुर्थे दिवसे दिवाकाले एव विसर्जनं कर्तुं शक्यते। इतरकार्येषु यदि रक्षासूत्रम् अस्माकं हस्ते भवति तस्य विसर्जनं पुनः द्वितीयदिने दिवाकाले एव रक्षासूत्रस्य विसर्जनं कर्तुं शक्यते। एवं करविन्यासं कृत्वा कङ्कतोन इति कश्चन मन्त्रः वर्तते। तेन मन्त्रेण रक्षासूत्रस्य विसर्जनं करणीयम् इत्युच्यते। एवं क्रमेण अंकुरार्पणविधिः समाप्तः, रक्षाबन्धः समाप्तः। उत्तरत्र भवति किम्? उत्तरत्र इदानीम् उपनयनकर्ता अथवा उपनयनकर्ता कः भवति? उपनयन संस्कारस्य कथनात् पूर्वं कर्ता कः भवति इत्यादिकं तत्र पीठिकारूपेण अन्यत् सर्वम् उच्यते। इदानीम् अत्रैव 12 पुत्राणां निरूपणं भवति। औरसपुत्रो नाम कः इत्येतत् सर्वं वक्तव्यं भवति।
तदागामिन्यां कक्षायां वयं पश्यामः। हरये नमः। श्रीकृष्णार्पणमस्तु।